नमस्ते। समृद्धि वार्ताः श्रूयन्ताम्। प्रवाचकः डॉक्टर मारार्जी। प्रधानवार्ताः। अमेरिकाराष्ट्रे विमानयोः मिथः सञ्जाते संघर्षणे मृतानां देहाः अवागच्छन्। सुनीता विलियम्स् स्वस्य बहिराकाशयात्रायां विशेष आलब्धिं प्राप्ता। नीलपन्मानिधि नूतन चलचित्रं कैरल्यां बहुमूल्यं सम्पाद्य पुरोगच्छति। वार्ताः सविस्तरम्। अमेरिकाराष्ट्रे बुधवासरे सञ्जाते विमानयोः मिथः संघर्षे 67 यात्रिकानां मध्येषु 40 मृतदेहाः अवागच्छन्। सुनीता विलियम्स् महोदया बहिराकाशे सञ्चरन्ती विशेष आलब्धिं प्राप्ता अस्ति। नासा बहिराकाशसङ्घस्य शास्त्रज्ञा भारतवंशजा च श्रीमती सुनीता विलियम्स् 62 खण्डाः 6 निमेषाश्च सञ्चार्य एव नूतनविजयं प्राप्तवती। अतः पूर्वशास्त्रज्ञायाः पेग्गी विग्नस् महोदयायाः विजयरेखाम् अभिभूय एव सा विजयपथं प्राप्ता। नीलपन्मानिधि नूतनमलयाळचलचित्रं द्विदिनाभ्यन्तरे बहुमूल्यं सम्पाद्य पुरोगच्छति। ज्योतिशङ्कर् इति यूना निर्देशनं कृते अस्मिन् चित्रे बेसिल् जोसफ्, सचिन् गोपु, लिजोमोल् जोस् प्रभृतयः अभिनेतारः सन्ति। धन्यवादः।